नीलकंठाय नमः हेरम्बाय नमः लंबजटाय नमः हयग्रीवाय नमः महोदराय नमः मदोत्कटाय नमः मंत्रिणे नमः मंगलस्वरूप प्रथमाय नमः प्राज्ञाय नमः विघ्नकर्त्रे नमः विघ्नान्तरे नमः विश्वनेत्रे नमः विराट्पते नमः श्रीपते नमः वत्सलाय नमः शृंगारिण्ये नमः आश्रितवत्सलाय नमः शीघ्रकारिण्ये नमः सरस्वताय नमः बलाय नमः बलोत्पिताय नमः भवात्मजाय नमः पुराणपुरुषाय नमः पुष्कराक्षाय नमः अग्रगामिन्ये नमः अग्रपूज्याय नमः मंत्रपूज्याय नमः श्यामीकरप्रभाय नमः सर्वये नमः सर्वव्यापिन्ये नमः सर्वगत्रे नमः सर्वनेत्रे नमः सर्वसिद्धिप्रदायकाय नमः पंचास्ताय नमः पार्वतीनंदनाय नमः कुमारगुरवे नमः अक्षोभ्याय नमः कुंजरासुरभंजनाय नमः मोदकप्रियाय नमः कांतिमते नमः इतिमते नमः कामिन्ये नमः कल्पत्रय फलप्रदाय नमः ब्रह्मचारिण्ये नमः ब्रह्मरूपिण्ये नमः ब्रह्मविद्यादेवताय नमः जिष्णवे नमः विष्णुप्रियाय नमः भक्तजीवनाय नमः जगमन्मदाय नमः ऐश्वर्यकारणाय नमः शिक्षकिन्नरसेविताय नमः गंगासुताय नमः गणाधीशाय नमः गंभीरनादाय नमः वटवे नमः अभीष्टवरदाय नमः ज्योतिषे नमः भावगम्याय नमः मंगलप्रदाय नमः अव्यक्तरूपाय नमः अपरागतपरागताय नमः सच्चिदर्णे नमः सखे नमः श्री गणपति देवताभ्यो नमः वरसिद्धि विनायक स्वामिने नमः नानाविध परिमलपत्र पुष्पपूजां समर्पयामि। वीडियो बाबू ఇంకా పెడితే ఇక్కడ ఏం చేస్తారంటే అది ఎందుకంటే మేము పెట్టించేది ఊళ్ళో ఎవరైనా పెద్దవాళ్ళు ఉంటే ఇంట్లో పెట్టుకుంటారని మేము అంటి ఇచ్చేస్తాం. ఇక్కడ ఏం చేస్తారు కొట్టడం ఆలస్యం పెట్టేస్తారు సత్యనారాయణ దేవి పెట్టేస్తారు. అది పెడితే ఫలితం ఉండదు.